जिहासु लोकं काले च देशे च मनो न सज्जे प्राणान्नियच्छेन् मनसा जिता असुः एतत् सर्वम् अभूत् मनश्च बुद्ध्या अमलया नियम्य क्षेत्रज्ञ एतां जनयेत् तम् आत्मनि आत्मानमात्मन्यवरुद्ध्य धीरो लब्धोपशान्तिर्विरमेत कृत्यात् एतत् एतद् वक्तव्यं वा? एतदेव वक्तव्यम्। मनश्च बुद्ध्यामलया नियम्य क्षेत्रज्ञ एतां निनयेत्तम् आत्मनि आत्मानम् आत्मनि अवरुध्य धीरः लब्धोपशान्तिः विरमेत कृत्यात्। जीवस्तो भगवान् विष्णुः क्षेत्रज्ञ इति गीयते। अत्र क्षेत्रज्ञः इति वर्तते। क्षेत्रज्ञशब्दस्य अर्थः कः? विष्णुः इत्यर्थः। एवञ्च क्षेत्रज्ञः इति कुतः उच्यते इति चेत् जीवः वर्तते, अस्मिन् शरीरे जीवो वर्तते, जीवान्तस्थः भवति भगवान् विष्णुः। अतः जीवान्तस्थितस्य विष्णोः अत्र क्षेत्रज्ञ इति उच्यते। देहस्थोऽपि स एवात्मा व्याप्तः अपि आत्मा इति मन्यते इति तत्त्वनिर्णये। मन इति तत् हरौ हरेः भवेन् नीतिः तदेकत्वस्य चिन्तनम् अन्यत्र तन्नियम्यादिचिन्तनं नीतिः उच्यते इति प्रकारसंहितायां। प्रकाशसंहिता इति कश्चन ग्रन्थः इदानीम् उपलब्धो वर्तते। तस्मिन् ग्रन्थे एवमुक्तं हरौ हरेः भवेन्नीतिः तदेकत्वस्य चिन्तनम्। अत्र किमुच्यते इदानीं? मनश्च बुद्ध्यामलया नियम्य क्षेत्रज्ञ एतां निनयेत् तम् आत्मनि इति उक्तम्। अत्र मनश्च मनसः अभिमानी देवः कः? इन्द्रः। अतः मनश्च इत्यस्य मनोभिमानिनम् इन्द्रञ्च मनः च मनोभिमानिनम् इन्द्रञ्च अमलया बुद्ध्या अर्थात् बुद्धिदेवतया उमया नियम्य तदधीनं स्मृत्वा अर्थात् बुद्धिदेवतया उमया नियम्य तदधीनं स्मृत्वा अर्थात् उमादेवी वर्तते। उमादेवी पुनः शङ्करस्य पत्नी वर्तते। शङ्करस्य पत्नी या उमा वर्तते सा पुनः इन्द्रं नियमनं करोति। यतः इन्द्रः उमायाः सकाशात् तारतम्य अवसरे सः कनिष्ठो भवति। अतः इन्द्रस्य नियामिका वर्तते उमादेवी। एतदत्र उच्यते इदानीं। मनश्च अर्थात् मनोभिमानिनम् इन्द्रञ्च अमलया बुद्ध्या इति वर्तते। अमलया बुद्ध्या इत्यस्य अर्थः कः? अस्माकम् अयमर्थः इति भाति, शुद्धबुद्धिः इति अर्थः भाति। तथा न अमलया बुद्ध्या इत्यस्य बुद्ध्या नाम बुद्धिदेवतया अमलया उमया उमादेव्या नियम्य अर्थात् तदधीनं स्मृत्वा एतां बुद्धिदेवताम् उमां
क्षेत्रज्ञे क्षेत्रज्ञे इति वर्तते। क्षेत्रज्ञे जीवान्तर्यामिनि हरौ निनयेत् नितरां तददीनां चिन्तयेत्। अर्थात् उमादेवी वर्तते, सा उमादेवी इंद्रादपि उत्कृष्टा वर्तते, परन्तु सा उमादेवी इंद्रं नियमयति। सा परन्तु सा इंद्रादेवी उमादेवी जीवान्तर्यामिणि हरौ निनयेत् नितरां तददीनां चिन्तयेत्। सा उमा एव अत्यन्तम् उत्कृष्टा इति भावना अस्माभिः नैव करणीया। किम् आलोचनीयं? सापि जीवान्तस्थितो वर्तते यः हरिः तददीना वर्तते इति अस्माभिः भावनीयम् इति उच्यते। तं क्षेत्रज्ञम् आत्मनि देहमध्यस्थे हरौ निनयेत् तदैक्येन चिन्तयेत्। निनयेत् अर्थात् एवञ्च क्षेत्रज्ञः कः? जीवान्तस्थितः हरिः। तादृश हरिम् आत्मनि देहमध्यस्थे हरौ निनयेत् अर्थात् तदैक्येन चिन्तयेत्। देहमध्यभागे हरिः वर्तते। अयं हरिः यः हरिः उमां नियमयति स एव हरिः अस्माकं देहमध्ये वर्तते इति देहमध्यस्थितस्य हरेः उमानियामकस्य हरेश्च ऐक्यं चिन्तयेत्। तं देहमध्यगतम् आत्मानं हरिम् आत्मनि सर्वगते हरौ अवरुद्य तदेकीभावेन संचित्य अनन्तरम् एवमुच्यते। देहमध्यगतम् आत्मानं हरिम् आत्मनि। एवञ्च यदि भगवान् हरिः अस्माकं देहमध्ये यदि भवति तर्हि सः हरिः सर्वत्र वर्तते वा न वा? सर्वत्रापि वर्तते। एवञ्च सर्वत्र स्थितः यः हरिः वर्तते स एव हरिः अस्माकं देहमध्यस्थितो वर्तते इति अस्माकं देहमध्यस्थितस्य हरेः तथैव व्याप्तरूपस्य हरेश्च ऐक्यम् अस्माभिः चिन्तनीयम्। अनन्तरं संचिन्त्य देहाद् उत्क्रम्य लब्धोपशान्तिः प्राप्त सर्वाधिकमङ्गलाख्य विष्णुरूपः धीरः कृत्यात् विधिनिषेधलक्षणात् कार्यात् विरमेत। अर्थात् तादृश हरिं संचिन्त्य एवञ्च हरिः यः वर्तते स एव हरिः अस्माकं देहस्थितो वर्तते। देहमध्यगतजीवान्तस्थितोऽपि वर्तते। उमायाः नियामकः उमा का सा उमा शिवस्य पत्नी। सा किं करोति? देवतानां नायकः यः इन्द्रः वर्तते तमपि नियामयति सा उमा। ताम् उमाम् अपि नियमयति कः? हरिः। सः हरिः कुत्र वर्तते? अस्माकं देहस्थितो वर्तते। सर्वत्र वर्तते वा न वा? वर्तते। एवञ्च सर्वत्र स्थितः एव हरिः अस्माकं देहस्थितो वर्तते। जीवमध्यगतोः स एव हरिः इत्येवं रूपेण हरेः सर्वोत्तमत्वविज्ञानम् अस्माभिः सम्पादनीयम्। देवोत्तमत्वविज्ञानं सर्वोत्तमत्वविज्ञानम् अस्माभिः सम्पादनीयम्। यदि एवं एकीभावेन चिन्त्य सर्वोत्तमत्वज्ञानं यदा भवति अस्माकं तदनन्तरं यदि देहात् अयं जीवः यदि उत्क्रामति तदानीं
लब्धोपशान्तिः तस्य मोक्षः भवत्येव इति उच्यते। प्राप्त सर्वाधिकमङ्गलस्य विष्णुरूपः धीरः अतः सर्वाधिकमङ्गलः कः लोके विष्णुः एव। तं विष्णुं प्राप्य सः जीवः कृत्यात् विधिनिषेधलक्षणात् कार्यात् विरमेत। अर्थात् तं जीवं विधिः न बध्नाति, निषेधोऽपि न बध्नाति। कुतः न बध्नाति? सः जीवः साक्षात् सर्वत्र व्याप्तम् अस्माकं देहस्थितो सः एव हरिः वर्तते। इन्द्रादिनियामिका या पार्वती वर्तते तस्यां ताम् अपि अयमेव नियमयति इति रूपेण सर्वोत्तमत्वज्ञानात् सर्वोत्तमत्वज्ञानं सम्पाद्य यदि जीवः अस्मात् शरीरात् उत्क्रम्य गच्छति तर्हि साक्षात् भगवन्तं विष्णुं हरिम् एव प्राप्नोति। यदि हरिं प्राप्नोति तदानीं तस्य मोक्षः इत्येव अर्थः। तदानीं मोक्षगतस्य जीवस्य पुनः विधिः न बध्नाति, निषेधोऽपि किमपि न करोति। एवञ्च विधिनिषेधात् अत्यन्तं दूरो भवति। अर्थात् प्राकृतलोकात् सः विलक्षणो भवति, मुक्तो भवति जीवः इति उच्यते। अत्र मनश्च बुद्ध्यामलयानि यम्य क्षेत्रज्ञ एतां निनयेत्तम् आत्मनि आत्मानमात्मन्यवरुध्य धीरो लब्धोपशान्तिः विरमेत कृत्यात् इति उक्तम्। एवञ्च अत्र अच्छा आचार्यैः किमुच्यते इति चेत् तात्पर्यं भागवत तात्पर्यं लिखितं मध्वाचार्यैः। तैः किमुच्यते? क्षेत्रज्ञ इति शब्दस्य जीवः इति अन्यैः अर्थः उच्यते, परन्तु एतैरुच्यते जीवस्तो भगवान् विष्णुः क्षेत्रज्ञ इति गीयते। देहस्थोऽपि स एवात्मा व्याप्तोऽप्यात्मेति बन्यते। देहे अयं स्थितो वर्तते हरिः यद्यपि, परन्तु स एव आत्मा व्याप्तः। सः एव व्याप्तः। एवञ्च व्याप्तश्चेत् आत्मा इति कथम् उच्यते इति चेत् स एव आत्मा व्याप्तः, व्याप्तोऽपि आत्मा इत्यपि सः बन्यते इति तत्त्वनिर्णयग्रन्थे उक्तम्। हरौ हरौ इत्यस्य हरेर्भवेन्नीतिः तदेकत्वस्य चिन्तनम्। हरौ तत्र श्लोके किमुक्तम् इति चेत् मनश्च तत्र मनश्च बुद्ध्यामलयानि यम्य क्षेत्रज्ञ एतां निनयेत् आत्म तम् आत्मनि इति उक्तम्। हरौ हरेर्भवेन्नीतिः तदेकत्वस्य चिन्तनम्। अन्यत्र तन्नियम्यादिचिन्तनं नीतिरुच्यते। तत्र नीतिः इति उक्तम्। नीतिः नाम अर्थः कः इति चेत् अन्यत्र तन्नियम्यादिचिन्तनं नीतिः। हरौ पुनः हरौ हरेः भवेन्नीतिः तदेकत्वस्य चिन्तनम्। एकस्य देहान्तस्थितस्य जीवान्तस्य जीव अन्तस्थितस्य हरेः व्याप्तरूपेण स्थितस्य हरेश्च एकत्वचिन्तनम् इति यद्वर्तते तच्चिन्तनं पुनः नीतिः इति एकत्र उच्यते। हरौ इयं नीतिर्भवति, अन्यत्र पुनः नियम्यादिचिन्तनं नीतिः। अर्थात् भगवान् सर्वोत्तमः सर्वान् देवान् अयमेव नियमयति इति यदि अस्माभिः चिन्त्यते तत् तादृशचिन्तनम् एव नीतिः इत्युच्यते इति प्रकाशसंहितायाम् उक्तम्। अतः अस्माभिः तादृशनीतिं विचिन्त्य कृत्यात् विरमेत इति उक्तम्। मनोभिमानिनः रुद्रस्याप्यन्यादीनत्वं चिन्तनीयम्
एवञ्च मनोभिमानी वर्तते रुद्रः अथवा अत्र एवमपि वक्तुं शक्यते मनोभिमानी वर्तते इन्द्रः इन्द्रं नियमयति उमा इति उक्तम् एकत्र अथवा मनोभिमानी वर्तते शिवः शिवस्यापि अन्यादीनत्वम् अस्माभिः चिन्तनीयम् इति अत्र उच्यते अतः अयम् एतादृश अर्थोऽपि अत्र क्षेत्रज्ञशब्दस्य शब्दम् आत्मशब्दद्वयञ्च जीवाद्यर्थत्वप्रतीतिः निरासाय प्रमाणेनैव उक्तं जीवस्तो भगवान् विष्णुः क्षेत्रज्ञ इति गीयते इति प्रमाणेन प्रकाशसंहितायाम् एतदुक्तम् अतः स एव विष्णुरेव आत्मा इत्यत्र इति भण्यते इति स एव विष्णुरेव क्षेत्रज्ञः विष्णुरेव आत्मा इति भण्यते क्षेत्रज्ञस्य आत्मनि आत्मनश्च व्याप्ते नीतिः न मनोबुद्ध्योः इव इति एतत् सर्वम् उक्तम् न यत्र कालो निमिषप्रभुः प्रभुः कुतो नु देवा जगतां यईशिरे न यत्र सत्त्वं न रजस्तमश्च न वै विकारो न महान् प्रधानम् पुनः उत्तमं भगवान् हरिः श्रीकृष्णः एव लोके अत्यन्तम् उत्तमो वर्तते अर्थात् सर्वोत्तमो वर्तते अन्यः कोऽपि सर्वोत्तमः अस्माकं हरेः अपि सर्वोत्तमः अन्यः कोऽपि नास्ति अयमेव अर्थः इदानीं पुनः विशदयति न यत्र कालः अनिमिषप्रभुः कालः इत्यस्य अत्र वायुः इत्यर्थः हरिश्च प्रकृतिश्चैव ब्रह्मवायु तथैव च सुपर्णशेषरुद्राश्च शक्रः सूर्य यमावपि अग्निर्यमानो अग्निः यमान् उदश्चैव कालशब्देरिताक्रमात् इति कालशब्दः वायौ अपि कालशब्दो वर्तते इति उच्यते एवञ्च पूर्वोक्ताः स्तु अपरोक्तानां प्रभवः सर्वशः मता इति उद्दामसंहितायाम् एतदुक्तम् इति अत्र पुनः भगवतः सर्वोत्तमत्वम् अत्र प्रतिपाद्यते इति उच्यते हरये नमः श्रीकृष्णार्पणमस्तु हरये नमः पद्मावती समीचीना नास्ति एवं किल किम् आरोग्यं सम्यक् नास्ति वा कदाचित् इदानीं सम्यक् अस्ति इदानीं सम्यक् अस्मि रष्यादेशं प्रति यदा गतवती तदानीं सम्यक् अभवत् तुलसी वर्तते अलेक्साण्डर् वर्तते मारियां नाम कीर्ति वर्तते कीर्ति वर्तते विक्टोरिया अपि अलेक्साण्डर् वर्तते हरये नमः हरये नमः अलेक्साण्डर् गोपीगीतं वदतु भोः अहं न जानामि न जानाति वा क्षन्तव्योऽस्मि अहं न जानामि न जानाति गोपीगीतं जगति तेदिकं जन्मना व्रजः श्रयत इन्दिरा साधु तत्र हि शश्वदत्र हि दयितदृश्यतां त्वां दिदृक्ष्यतां त्वयि गता सभः त्वां विचिन्वते मधुरया गिरा वल्गुवाक्यया बुधमनोज्ञया पुष्करेक्षण विधिकरीरिमा वीरमुह्यतीः अधरसीधुना आप्याययस्वनः मारियम्म वदतु
Скажите что-нибудь, Марианна? Кимапи вактавьям? किमपि पद्मावती श्लोकं वदतु कं श्लोकं? गोपीगीतं जगति तेदिकं पुनः प्रथमं श्लोकं जन्मना व्रजा श्रयत इन्दिरा शाश्वतात्रही दैतदृश्यतं दीक्षुतावकाश त्वैन्द्रितासः त्वं विचिन्वते अनन्तरं शरदुदाशये साधुजातसात् सरसिंजोदरा श्रीमुखादृशा सुरतनाथते अशोकदासिका वरदनीनतो नेह किं वदा विषञ्जलाप्ययात् या वराक्षसात् वर्षमारुतात् वैन्युतानलात् वृषमयात्मजात् विश्वतोऽभयात् ऋषभते वयं रक्षितामुहो न खलु गोपिका नन्दनो भवान् अखिलदेहिनाम् अन्तरात्मद्रे विघ्नसार्थितो сатвадам. Все, хватит записывать.